नन्दिकेश्वर उवाच कैलासस्योत्तरे शृङ्गे शुद्धस्फटिकसन्निभे तमोगुणविहेनेतु जरामृत्युविवर्जिते सर्वतीर्थास्पदाधारे सर्वज्ञानकृतालये जलिपुटो ब्रह्मा ध्यानासीनं सदाशिवम् पप्रच्छप्रणतो भूत्वा जानुभ्यामवनिं गतः सर्वार्थसम्पदाधारो ब्रह्मालोकपितामहः ब्रह्मोवाच केनोपायेन देवेश चिरायुर्लोमशो भवतु तन्मे ब्रूहि महेशान लोकानां हितकाम्यया श्री सदाशिव उवाच शृणु ब्रह्मन् प्रवक्ष्यामि चिरायुर्मुनिसत्तमः सञ्जातो कर्मणा येन व्याधिमृत्युविवर्जितः तस्मिन्नेकार्णवे घोरे सलिलौघपरिप्लुते कृतान्तभयनाशाय स्तुतो मृत्युञ्जयशिवः तस्य सङ्कीर्तनान्नित्यं मर्त्यो मृत्युविवर्जितः त्वमेव कीर्तयन् ब्रह्मन् मृत्युञ्जेतुं न संशयः लोमश उवाच देवाधिदेवदेवेश सर्वप्राणभृतां वर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते देहिनां जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युञ्जय नमोऽस्तु ते हेमादृशिखराकार सुधावीचिमनोहर पुण्डरीकपरं ज्योतिर्मृत्युञ्जय नमोऽस्तु ते ध्यानाधारमहाज्ञानसर्वज्ञानैककारण का परित्रातासि लोकानां मृत्युं जय नमोऽस्तु ते निहता कालेन सदेवासुरमानुषाः गन्धर्वाप्सरसश्चैव सिद्धविद्याधरास्तथा साध्याश्च वसवो रुद्रास्तथाश्विनिसुता उभौ मरुतश्च दिशो नागाः स्थावराजङ्गमास्तथा अनङ्गेन मनोजेन पुष्पचापेन केवलं जितः सोऽपि त्वया ध्यानान्मृत्युञ्जय नमोऽस्तु ते ये ध्यायन्ति परां मूर्तिं पूजयन्त्यमराधिप न ते मृत्युवशं यान्ति मृत्युञ्जय नमोऽस्तु ते त्वमोङ्कारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिशक्तीनां मृत्युञ्जय नमोऽस्तु ते स्थावरेजङ्गमेवापि यावत्तिष्ठति मेदिनी जीवत्वित्याह लोकोऽयं मृत्युञ्जय नमोऽस्तु ते सोमसूर्याग्निमध्यस्थ व्योमव्यापिन् सदाशिवः कालत्रयमहाकालमृत्युञ्जय नमोऽस्तु ते प्रबुद्धे चा प्रबुदे चमेवृजस जगत् सृष्टि देश मृत्युंजय नमोस्तुते व्योमन व्योमूपोसी तेजस्सि ते ज्ञान ज्ञानों मृत्युंजय नमोस्तुते जगज्जीव जगत् जगत प्रभु कारणं सर्वतीर्थानां मृत्युञ्जय नमोऽस्तु ते नेतात्वमिन्द्रियाणां च सर्वज्ञानप्रबोधकः साङ्ख्ययोगश्च हंसश्च मृत्युञ्जय नमोऽस्तु ते रूपातीतस्वरूपश्च पिण्डस्थापदमेव च चतुर्युगकलाधारमृत्युञ्जय नमोऽस्तु ते रेचके वह्निरूपोऽसि सोमरूपोऽसि पूरके कुम्भकेशिवरूपोऽसि मृत्युञ्जय नमोऽस्तु ते क्षयंकरोसि पापानां पुण्यानामपि वर्धनं हेतुस्त्वं श्रेयसां नित्यं मृत्युञ्जय नमोऽस्तु ते सर्वमायाकलातीत सर्वेन्द्रियपरावरा सर्वेन्द्रियकलाधीशमृत्युञ्जय नमोऽस्तु रूपं गन्धोरसस्पर्शः शब्दः संस्कार एव च त्वत्तः प्रकाश एतेषां मृत्युञ्जय नमोऽस्तुते चतुर्विधानां सृष्टीनां हेतुस्त्वं कारणेश्वर भावाभावपरिच्छिन्नमृत्युञ्जय नमोऽस्तु ते त्वमेको निष्कलो लोके सकलम् भुवनत्रयम् अतिसूक्ष्मातिरूपस्त्वम् मृत्युञ्जय नमोऽस्तु ते त्वम् प्रबोधस्त्वम् आधारस्त्वं बीजं भुवनत्रयम् सत्वं रजस्तमस्त्वं हि मृत्युञ्जय नमोऽस्तुते त्वं सोमस्त्वं दिनेशश्च तमात्मा प्रकृते पर अष्ट्रिश्कथ मृत्युंजय नमोस्तु तेन्द्रिियाम आधार सर्वूतगणाश्रय सर्वज्ञानमंद मृत्युंजय नमोस्तु तेभूतां गुणाधी सर्वानंदमार तो सर्वा मृत्युंजय नमोस्तु ते त्वं यज्ञः सर्वयज्ञानां त्वं बुद्धिर्बोधलक्षणा शब्दब्रह्म त्वमोङ्कारो मृत्युञ्जय नमोऽस्तु ते श्रीसदाशिव उवाच एवं सङ्कीर्तयेद्यस्तु शुचिस्तद्गतमानसः भक्त्या शृणोति यो ब्रह्मन्न स मृत्युवशो भवेत् न च मृत्युभयं तस्य प्राप्तकालञ्च लङ्घयेत् अपमृत्युभयं तस्य प्रणस्यति न संशयः व्याधयो नोपपद्यन्ते नोपसर्गभयं भवेत् प्रत्यासन्नान्तरे काले शतैकावर्तने कृते मृत्युर्नजायते तस्य मुञ्चति निश्चितम् पञ्चम्यां वा दशम्यां वा पौर्णमास्यामथापि वा शतमावर्तयेद्यस्तु शतवर्षं सजीवति तेजस्वी बलसम्पन्नो लभते श्रियमुत्तमां त्रिविधं नाशयेत्पापं मनोवाक्ताय सम्भवम् अभिचाराणि कर्माणि कर्माण्याथर्वणानि च क्षीयं तेनात्र सन्देहो दुःस्वप्नञ्च विनश्यति इदं रहस्यं परमं देवदेवस्य शूलिनः दुःखप्रणाशनं पुण्यं सर्वविघ्नविनाशनम् इति श्रीशिवब्रह्मसंवादे श्रीमृत्युञ्जयस्तोत्रम्